ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। सर्वेभ्यः नमस्काराः। संस्कृतभारती अमेरिकायां ह्यः आगस्ट् 17 आरभ्य संस्कृतसप्ताहस्य आचरणं प्रचलत् अस्ति। अद्य द्वितीये दिने अहं शान्तिः वर्जीनियातः श्यामसुन्दरमहोदयः बालशिक्षणपक्षतः एकं प्रस्तुतिं कुर्वः। नमः सर्वेभ्यः। अद्यतनकार्यक्रमः विलक्षणः भविष्यति। अस्माकं बालशिक्षणे अनेके स्तम्भाः सन्ति। मातापितरः, शिक्षकाः, बालाः एवं तेषां सर्वेषाम् अनुभवम् अत्र कदम्बरूपेण दर्शयामः। आरम्भात् पूर्वं भगिनी एकं प्रश्नं पृच्छामि। भवती जानाति किम्? अद्यतनकार्यक्रमस्य अन्ते रत्नसदृशः एकः अंशः अस्ति। एवं वा महोदय, कः अंशः? न जानामि। इदानीं न वदामि भगिनी, प्रतीक्षां करोतु, अन्ते एव दर्शयामि। अस्तु, प्रतीक्षां करोमि। अस्माकं कार्यक्रमाणां प्रारम्भः सर्वदा गीतेन भवति। तदनु शिल्पा भगिनी एकं गीतं गायति। नमः सर्वेभ्यः। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणं, संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे। लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। चिन्तितं व्रतमिदम् आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने। चिन्तितं व्रतमिदम् आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने। परजनैरपि व्रतं कारयाम जीवने। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। संस्कृतेन चिन्तनं मानसोल्लासनं, संस्कृतेन लेखनं सर्वकार्यसाधनं। संस्कृतेन चिन्तनं मानसोल्लासनं, संस्कृतेन लेखनं सर्वकार्यसाधनं। संस्कृतेन भाषणं भरतवर्षभूषणं, संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणं। संस्कृतेन पाठनं संस्कृताय अर्पणं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। धन्यवादः। भगिनी, बालशिक्षणस्य मुख्य उद्देशः कः? उत्तमः प्रश्नः महोदय। अस्माकं संस्कृतबालाः एव तस्य उत्तरं ददति। पश्यामः। अस्तु। नमस्ते, मम नाम दीपा। अहं राष्ट्रीयस्तरे बालशिक्षणसंयोजिका अस्मि। संस्कृतभारत्याः बालशिक्षणस्य लक्ष्यमस्ति बालाः संस्कृते श्रोतारः, सम्भाषितारः, पठितारः, लेखितारः, वक्तारः, अनुरागिणः भवन्तु। वयं सर्वे संस्कृतबालाः। जयतु संस्कृतम्! जयतु बालशिक्षणम्!
बालाः इत्युक्ते ग्रहणग्राहणपटवः इति एकं निर्वचनमस्ति। अतः भगिनी, अहं चिन्तयामि वयमपि संस्कृतबालाः एव। जयतु बालशिक्षणम्। अस्माकं बालाः किं वदन्ति? तेषाम् अनुभवः अपि ज्ञातव्यः खलु? आं भगिनी, उत्तमः प्रश्नः। निश्चयेन ज्ञातव्यः। एतदर्थं वयम् अस्माकं बालान् बहून् प्रश्नान् पृष्टवन्तः। किमित्युक्ते ते किमर्थं संस्कृतम् इच्छन्ति, ते किमर्थं भारतीय बालशिक्षणे साहाय्यं कर्तुम् इच्छन्ति, अग्रे गत्वा तेषां मनसि संस्कृतस्य विषये किं किम् अस्ति, किं कर्तुम् इच्छन्ति, एतादृश बहून् प्रश्नान् पृष्टवन्तः। ते आनन्देन तेषां प्रतिस्पन्दं दृश्यमुद्रणरूपेण दत्तवन्तः। अतः प्रथमम् अस्माकं साफल् छात्राणां वचनानि शृणुमः। नमस्ते, मम नाम चिन्मयी। अहं संस्कृतभारत्याः बालशिक्षणे लेवल् 6 समापितवती, अनन्तरं साफल् अपि समापितवती। मह्यं संस्कृतं बहु रोचते। बाल्यात् संस्कृतवर्गेषु क्रीडाः क्रीडितवती, अहं संस्कृतं पठितवती। मम शिक्षकाः उत्साहं जनयन्तः छात्रान् आनन्देन पाठितवन्तः, अतः तान् दृष्ट्वा अहमपि बालशिक्षणे साहाय्यं कर्तुम् इच्छामि। यदा अहं साफल् द्वितीये वर्गे आसं तदा अहं बालशिक्षणे उपशिक्षिकारूपेण कार्यम् आरब्धवती। अहं बालान् पाठयितुम् इच्छामि। अहं प्रतिवर्गं छात्रैः सह संस्कृतक्रीडाः क्रीडामि। अत्यन्तम् आनन्दं प्राप्नोमि। आजीवनं संस्कृतकार्यं कर्तुम् अहं नितरां प्रेरिता अस्मि। धन्यवादः। नमस्ते, मम नाम अभिनवः। अहं 10मे वर्गे पठामि। यदा अहं 4थे वर्गे आसं तदा मम संस्कृतभारत्याः परिचयः अभवत्। बालशिक्षणस्य क्रीडाद्वारा पाठनं, प्रकल्पद्वारा पाठनं, शिक्षकाणां पाठने आसक्तिः मह्यं रोचन्ते। अतः संस्कृतमेव मम प्रियतमभाषा इति ज्ञातवान् अहम्। इदानीम् अहं साफल् समापितवान्। शिक्षकैः प्रेरितः अहं मम विद्यालये संस्कृतभारत्याः प्रचारं कर्तुम् इच्छामि। प्रथमम् अहं संस्कृतगोष्ठ्याः निर्माणं करिष्यामि। तत्र अहं संस्कृतस्य ऑरिजिन्, स्प्रेड् एण्ड् इन्फ्लुएन्स् विषयेषु चर्चां करिष्यामि। साफल् कार्यक्रमः, तस्य उपयोगाः इत्यादि विवरणानि सह छात्रेभ्यः दास्यामि। ते संस्कृतभारत्याः साहाय्यं कथं कर्तुं शक्नुवन्ति इत्यपि सूचयिष्यामि। अहं पोस्टर्स् एण्ड् अनौन्स्मेण्ट्स् अपि उपयुज्य संस्कृतप्रचारं करिष्यामि। धन्यवादः। जयतु संस्कृतं, जयतु संस्कृतभारती। सर्वे जनाः सुखिनो भवन्तु। नमस्ते, मम नाम नन्दिनी। अहम् 11 वर्गे पठामि। अहं गत 9 संवत्सरेभ्यः संस्कृतं पठन्ती अस्मि। मम जीवने संस्कृतम् अतिमुख्यम् अस्ति। अहं शास्त्रीयसङ्गीतस्य, नाट्यस्य च अध्ययनं करोमि। अहं संस्कृतपठनात् पूर्वं यदा श्लोकान् पठामि स्म तदा अहं तस्याः अर्थं न अवगच्छामि स्म, परन्तु इदानीम् अहं सम्यक् अवगन्तुं शक्नोमि। भारतीयसनातनसंस्कृतिः अस्माकं जीवने तस्य प्रामुख्यं च सम्यक् अवगच्छामि। एतत् संस्कृतपठनेन एव साधितं। मम कृते एतत् संस्कृतमातुः उपायम् इति चिन्तयामि। मम शिक्षकाः उत्तमरीत्या पाठयन्ति, साहाय्यं कुर्वन्ति, उत्साहं जनयन्ति च। अतः एव वर्षत्रयेभ्यः केन्द्रे बालशिक्षणेन उपशिक्षिकारूपेण अहं बालान् पाठयामि। बहु आनन्दम् अनुभवामि च। मम हृदये संस्कृतभारत्याः महत् स्थानम् अस्ति। धन्यवादः। बहु उत्तमम्। एते एव अस्माकं भाविशिक्षकाः भविष्यन्ति इति न कोऽपि सन्देहः। एते एव न भगिनी, अस्माकं L5 L6 छात्राः किं वदन्ति इति पश्यामः।
नमस्ते, मम नाम हजितः। अहम् 8मे वर्गे पठामि। संस्कृतभाषा बहु सुन्दरभाषा अस्ति। अहं संस्कृतभारत्यां संस्कृतलेखने, पठने, सम्भाषणे च ज्ञानं प्राप्तवान्। संस्कृतभारत्यां मम अनेके मित्राणि सन्ति। तत्र सर्वदा उत्साहपूर्णवातावरणं भवति। इदानीम् अहं द्वितीयस्तरे पठामि। पठनानन्तरं संस्कृतभारत्यां बालकान् पाठयितुम् इच्छामि। किमपि साहाय्यम् आवश्यकं चेत् तदपि कर्तुम् इच्छामि। धन्यवादाः। नमस्ते, मम नाम वंशीकृष्णः। अहं गतवर्षे संस्कृतभारत्यां L6 वर्गः समापितवान्। अहं संस्कृतं पठितुम् इच्छामि, यतः संस्कृते अस्माकं भारतीयसंस्कृतिम् अपि च साम्प्रदायान् ज्ञातुं शक्यते। अपरम् अहं संस्कृतभारत्याः पाठनपद्धतिम् इच्छामि। अत्र पाठान् क्रीडाद्वारा पाठयन्ति। अहं क्रीडाः निर्मातुं शिक्षकाणां साहाय्यं करोमि। संस्कृतभारत्यां पठनं महानन्दकरं भवति। सर्वे निश्चयेन संस्कृतं पठन्तु। सुखी भवन्तु। जयतु संस्कृतम्। नमस्कारः, मम नाम इन्द्राक्षी अय्यल सोमयाजुला। मह्यं संस्कृतम् अतीव रोचते। किमर्थं नाम यदा अहं प्रथमवारं संस्कृताक्षराणि पठन्ती आसम्, तदा तानि अक्षराणि रचयितुं लघु लघु चित्राणि इति मतवती। यदा अहं वर्धमानः अस्मि, तदा भाषायाः वैशिष्ट्यं जानन्ती अस्मि। यत् प्रत्येकपदस्य लिङ्गः शब्दम् अनुसृत्य भवति। विवचनं केवलं संस्कृते एव अस्ति। अन्यासु भारतीयभाषासु विवचनं नास्ति। आङ्ग्लभाषायामपि नास्ति। मम मातृभाषा तेलुगुभाषा। तत्र अत्यधिकानि संस्कृतपदानि सन्ति। अन्यासु भाषासु अपि अत्यधिकानि संस्कृतपदानि सन्ति इति अपि ज्ञातवती। तदा अहं ज्ञातवती सर्वाः भाषाः संस्कृतभाषायाः उत्पन्नाः इति। यदा संस्कृतभाषणं करोमि वा शृणोमि, तदा सङ्गीते इव ताललयबद्धताम् अनुभवामि। संस्कृते मम आनन्दः अस्ति। अतः अहं संस्कृतम् अतीव इच्छामि। नमस्कारः, धन्यवादः। अद्भुतम्। एतान् छात्रान् दृष्ट्वा इदानीम् आश्वासनं प्राप्तवती यत् ते अस्माकं बालशिक्षणस्य कार्यं भविष्ये सम्यक् सारयन्ति इति। निस्सन्देहः भगिनी, निस्सन्देहः। अस्माकं बालशिक्षणे न केवलं पाठनं, लेखनं, सम्भाषणम् इति पाठयामः, संस्कृतिसम्बद्ध अंशान् अपि पाठयामः। इदानीं मयूखा कृष्णा इति बालिकाद्वयं भर्तृहरेः नीतिशतकात् एकं सुभाषितं गायति। शृणुमः। नमस्ते, मम नाम कृष्णशरण्या। नमस्ते, मम नाम लक्ष्मी मयूखा। इदानीम् अहम् एकं सुभाषितं गायामि। अहं तस्य तात्पर्यं वदामि। केयूराणि न भूषयन्ति पुरुषं, हारान चन्द्रोज्ज्वलाः, न स्नानं न विलेपनं न कुसुमं, नालङ्कृता मूर्धजाः, वाण्येका समलङ्करोति पुरुषं, या संस्कृता धार्यते, क्षीयन्ते खलु भूषणानि सततं, वाग्भूषणं भूषणम्। बाहुभूषणानि केयूराणि, उज्ज्वलाहाराः,
स्नानं सुगन्धादि चन्दनाद्यङ्गरागलेपनं सम्यक् प्रसादिताः केशाः च पुरुषं न अलङ्कुर्वन्ति परन्तु व्याकरणेन शास्त्रैः च सुपरिष्कृता संस्कृता वाणी या हि पुरुषैः धार्यते तादृशी वाणी तं पुरुषं सम्यक् रूपेण अलङ्करोति। लोकप्रसिद्धानि केयूरकुण्डलानि सर्वाण्यपि अलङ्काराणि कालक्रमेण नश्यन्ति परन्तु वाणीरूपः अलङ्कारः एव चिरस्थायी भवति अतः सः एव वास्तविकः अलङ्कारः। Bracelets do not decorate a person, nor do necklaces which shine like a moon, nor does bathing, nor anointments, nor flowers, nor beautiful hairs. Only refined speech can decorate a person. All other ornaments are temporary, but the ornament of speech never goes away, and therefore it is a permanent ornament. धन्यवादाः। बहु उत्तमम्। एवं संस्कृतिसम्बद्धान् अंशान् ज्ञात्वा बालाः संस्कृताः भूत्वा वज्रवत् प्रकाशन्ते। निश्चयेन भगिनी। महोदय, एतद् वदतु, भवान् भवतः पुत्र्यो संस्कृतभारत्यां योजितवान् किम्? आं भगिनी, निश्चयेन योजितवान्। किमर्थं योजितवान् भवान्? किमर्थं नाम मम मातृभाषा तेलुगु भगिनी। अहं चिन्तयामि यः भाषां सम्यक् जानाति सः संस्कृतं सम्यक् अवगच्छति। तेलुगु संस्कृतिम् अहं जानामि, तेलुगुभाषां सम्यक् जानामि इति कृत्वा एवं सनातनसंस्कृतेः मूलाधारभाषा तु संस्कृतम् अस्ति। अतः यः संस्कृतं सम्यक् जानाति सः संस्कृतिं सम्यक् अवगन्तुं शक्नोति। इत्यनेन कारणेन अहं मम पुत्र्यौ संस्कृतभारत्यां योजितवान्। संस्कृतं पठित्वा ते अपि संस्कृतिं सम्यक् अवगच्छताम् इति मम इच्छा। मम विषयं त्यजतु भगिनी, अस्माकं विनोद महोदयः किं वदति इति पश्यामः। नमो नमः सर्वेभ्यो संस्कृतबान्धवेभ्यो संस्कृतदिनोत्सवस्य शुभाशयाः। यथा अस्माकं संस्कृतगीतमस्ति खलु, संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु, तथैव मम कुटुम्बे अपि संस्कृतप्रभावः अस्ति इति अहं निश्चयेन वक्तुं शक्नोमि। मम पुत्री यदा लघ्वी आसीत् तदा अस्माकं मनसि एकः प्रश्नः आगतः, भारतीयभाषासु कां भाषां सा पठतु इति। येन सा न केवलम् अर्थम् अवगच्छति अपि च सरलतया सम्भाषणम् अपि कर्तुं शक्नुयात् इति। तस्मिन् समये एव तस्याः श्लोकशिक्षकः किमर्थं संस्कृतं मा पठतु, सा सर्वं सम्यक् रीत्या अवगच्छति इति सः आदिष्टवान्। वयमपि विचिन्त्य सर्वे कुटुम्बजनाः संस्कृतं पठनम् आरब्धवन्तः। 7 वर्षेभ्यः अनन्तरम् इदानीं मम पुत्री स्थानीय बालकेन्द्रे सहायं करोति। साफल् समाप्य बालानां मनसि संस्कृतिं प्रति प्रीतिं जनयति। विद्यालये अपि सरलरीत्या जर्मन् भाषां पठितवती। मात्रा सह भगवद्गीतायाः अध्ययनं करोति। एतादृशप्रभावः सर्वत्र भवतु इति प्रार्थयन् विरमामि। नमस्ते। उत्तमम्। संस्कृतकेन्द्रस्य मुख्यं लक्ष्यं संस्कृतकुटुम्बनिर्माणं। तदर्थम् एतादृशाः मातापितरः मुख्यं पात्रं वहन्ति। सत्यं भगिनि। संस्कृतभारत्याः अपरः कीलकस्तम्भः शिक्षकः। शिक्षकाणां निस्वार्थसेवया समर्पणभावेन अस्माकं बालशिक्षणं चलति। अर्वैन् केन्द्रस्य कार्यकर्त्री सुनीता भगिनी तस्याः अनुभवं कथयति। शृणुमः। नमः सर्वेभ्यः।
मम नाम सुनीता कोप्पर्। अहं संस्कृतभारत्याः अर्बैन् केन्द्रस्य कार्यकर्त्री अस्मि, अपि च तत्रत्य बालशिक्षणसंयोजिका अस्मि। 2018 वर्षे इत्युक्ते 2018 तः संस्कृतभारत्याः परिचयः अस्ति मम। अनुवादेन विना भगवद्गीतायाः अध्ययनं कर्तुं मम मनसि प्रबला इच्छा आसीत्। तथापि अहमेव साक्षात् पठित्वा अवगन्तुं शक्नोमि इति अहं न चिन्तितवती। परन्तु यदा संस्कृतभारत्याः 10 दिनात्मकं सम्भाषणशिबिरम्, अभ्यासपुस्तकम् आधारितां कक्षां च गतवती, ततः अहं स्फूर्तिं प्राप्तवती। पठितुं शक्नुमः, किञ्चित् वा भाषायाः अवगमनं भवितुं शक्यते इति अवगतवती। ततः मम गृहे अपि संस्कृतपठनं, बालयोः सह संस्कृतपाठनम् आरब्धम्। अग्रे गत्वा बालशिक्षणस्य परिचयः जातः। प्रथमं सहायिकारूपेण, तदनन्तरं मुख्यशिक्षिकारूपेण भागम् ऊढवती। छात्रेभ्यः पाठनं मयि इतोपि स्फूर्तिम् अजनयत्। ते एव मां प्रेरितवन्तः। I was very inspired by the children in the class and they motivated me to further continue learning. तेषां मनस्सु ये प्रश्नाः उद्भूताः, तेषां प्रश्नानाम् उत्तरदानसमये तैः छात्रैः सह चर्चा इत्यादि घटनाः मां प्रेरितवत्यः। पृथक् रीत्या चिन्तनमपि प्राप्तम्। काले भाषायाः महत्त्वं किञ्चित् अधिकं ज्ञातवती, अस्माकं संस्कृतेः महत्त्वम् अवगतवती। एषः मम अनुभवः अस्ति। यदि वयं भाषायाः पोषणं, संस्कृतेः पोषणम्, आचरणं कुर्मः, तेन छात्रेभ्यः प्रबलः प्रभावः वर्तते। बालानां चिन्तने एव परिवर्तनं भवति. Our passion reflects in the students as well. They also develop a lot of appreciation to the culture, towards the language, and develop new perspective and attitude towards life in general. पाठनस्य प्रभावं दृष्ट्वा अहम् अधिकम् उत्साहं, स्फूर्तिं प्राप्तवती. The impact that we see in the students is very motivating and very fulfilling. अतः एव अधुना बालशिक्षणसंयोजिकारूपेण कार्यं करोमि। एतत् कार्यं मम प्रियकार्यमस्ति। सर्वे कार्यकर्तारः अपि बहु सम्यक् कार्यं कुर्वन्ति, सेवाभावेन कुर्वन्ति। तदपि मम कृते स्फूर्तिदायकम्। Every Karyakarta in Sanskrit Bharati is so warm, so willing to work with us and very selfless. And everybody is ready to put their 100% for the benefit of children. एकरीत्या संस्कृतभारती संस्कृतगणः सत्सङ्गः एव वर्तते। मम कृते संस्कृतं, संस्कृतकार्यं जीवनस्य उद्देशमपि कल्पयति। अहं किं करोमि जीवने इति यदि सिंहावलोकनं करोमि चेत् संस्कृतकार्यं करोमि, किञ्चित् वा सेवां करोमि इति चिन्तनं मम कृते आनन्दं जनयति। हार्दम् अहम् अन्यान् अपि आह्वयामि, आगत्य संस्कृतकार्यं कुर्मः मिलित्वा इति। धन्यवादः। बहु उत्तमरीत्या उक्तवती भगिनी। एतादृशाः शिक्षकाः बालशिक्षणे अनेके सन्ति। एतदस्माकं सौभाग्यम्। सत्यं भगिनी। परन्तु भगिनी, एकं वदतु, अस्माकं शिक्षकाः कुतः प्रेरणां प्राप्नुवन्ति? कार्यरताः कथं भवन्ति? विद्यामीनाक्षी भगिनी इति अस्माकं सैन् रमोन् केन्द्रस्य बालशिक्षणसंयोजिका अस्ति। एतद्विषये तस्याः कथनं शृणुमः। अस्तु। नमस्ते, मम नाम मीनाक्षी। अहं कैलिफोर्निया राज्ये वसामि। अहं 19-2000 आरभ्य सैन् रमोन् केन्द्रे शिक्षिका अस्मि। अहं बालशिक्षणे पाठयितुं कथं प्रेरणां प्राप्तवती इति किञ्चित् वक्तुम् इच्छामि। प्रथमवारं 15-2000 वर्षे संस्कृतभारत्याः शिबिरे अहं भागम् ऊढवती। तत्र शिक्षकाः, प्रौढाः च संस्कृतेन परस्परं सम्भाषितवन्तः। तद् दृष्ट्वा मम तस्मिन् दिने मम मनसि एकं सङ्कल्पं कृतवती। अहमपि संस्कृतं पठामि, संस्कृतेन सम्भाषणं करोमि, सर्वान् संस्कृतशिक्षणं प्रति प्रेरयामि इति।
संस्कृतभारत्याः पाठनपद्धतिः संस्कृतेन संस्कृतं मह्यं बहु अरोचत। एषा एका विशिष्टा पद्धतिः। संस्कृतकेन्द्रे वर्गं गत्वा सम्भाषण अंशान् पठितवती। तेन मम आत्मविश्वासः वर्धितः। भाषां सुलभरीत्या अनुवादं विना पठितुं, सम्भाषयितुं, पाठयितुं शक्नुमः इति मम शिक्षकाः दर्शितवन्तः। संस्कृतकेन्द्रे शिक्षकाः प्रतिसप्ताहम् एकत्र सम्मिल्य पाठयन्ति। तेन शिक्षकैः सह अभिमुखमेलनानि प्रतिसप्ताहम् अभवन्। तैः सह मेलनेन मम उत्साहः संस्कृतज्ञानम् इतोपि वर्धितः आसीत्। मैत्रीभावना अपि वर्धिता आसीत्। संस्कृतकेन्द्रे प्रौढछात्रैः सह बालाः अपि संस्कृतं पठितुम् आगच्छन्ति स्म। संस्कृतभाषायां बालानां रुचिः बाल्यकालात् एव भवतु इति मम चिन्तनम्। बाल्यकाले यदि संस्कृतम् अधीतम् अस्ति तर्हि भाषया सह सम्बद्धः सहजः भवति। एतेन चिन्तनेन अहं केन्द्रे बालशिक्षिका अभवम्। प्रतिवर्गं बालैः सह क्रीडन्ती पाठ्यांशान् बोधयामि। बालेभ्यः अहं भारतीयसंस्कृतेः विषयान् अपि पाठयामि। प्रतिवर्षस्य अन्ते संस्कृतोत्सवे बालाः नाटकानि, रूपकाणि, गीतानि, प्रदर्शिनीः कुर्वन्ति। आवर्षं ये पठिताः विषयाः सन्ति तेषां प्रदर्शन्यः अपि भवन्ति। बालानां प्रदर्शिनीः, रूपकानि दृष्ट्वा अहं तृप्तम् अनुभवामि। सर्वदा मम स्मृतिपथे एतत् वाक्यं भवति। भारतीयसंस्कृतिः गङ्गाजलं, संस्कृतभाषा कनककलशः। यथा कनककलशेन गङ्गाजलं भवति तथा संस्कृतभाषा भारतीयसंस्कृतिः भवति। भवन्तः अपि संस्कृतं पठन्तु, पाठयन्तु इति प्रार्थये। धन्यवादः। जयतु संस्कृतं, जयतु भारतीयसंस्कृतिः। पश्यतु महोदय, परस्परं भावयन्तः इति गीतायाम् अस्ति खलु, तथा कथं प्रौढशिक्षकाः छात्रान् प्रेरयन्ति, ततः ते छात्राः अग्रे गत्वा बालशिक्षकाः भवन्ति, पुनः ते बालान् प्रेरयन्ति। एवमेव अस्माकं संस्कृतसेवाचक्रं प्रवर्तमानं भवति। अङ्गीकरोमि भगिनी। अपि च चिन्तयामि, सम्यक् पाठयितुम् अस्माकं शिक्षकाः सम्यक् प्रशिक्षिताः भवन्तु। प्रशिक्षितानां पाठनं विलक्षणं भवति खलु? सत्यं महोदय। तर्हि प्रशिक्षणं दातुं तादृशाः अनुभवी शिक्षकाः सन्ति किम्? बहवो सन्ति भगिनी। अस्माकं प्रशिक्षणप्रमुखा ललिता भगिनी अस्ति खलु, सा उत्तमरीत्या प्रशिक्षणं ददाति। सा संस्कृतकार्यम् एका पूजा इव मन्तव्यम् इति सूचितवती। एवं वा? अहमपि द्रष्टुकामा अस्मि। कृपया दर्शयतु, दृश्यमुद्रणम् अस्ति चेत्। दर्शयामि। संस्कृताय जीवनं तत् कथम् अर्पयन्ति? तर्हि वर्गं प्रति गच्छन्ति, वर्गस्य पूर्वसिद्धतां कुर्वन्ति, वस्तुसङ्ग्रहणं कुर्वन्ति। एवं चिन्तयन्तु, पूजा चलति, पूजार्थं पुष्पाणां चयनं भवति खलु। भवती उद्यानं गत्वा, वाटिकां गत्वा पुष्पाणां चयनं करोति खलु, तथा वस्तूनां चयनं, पाठ्योपकरणानां चयनं करोति। पूजार्थं, संस्कृतपूजार्थं तत् कार्यं चलति। चित्राणां मुद्रणं नाम स्तोत्राणां मुद्रणं। वर्गे बालानां पाठनं नाम सरस्वत्याः पूजनं। तर्हि संस्कृतपाठनं नाम एकं कार्यं नास्ति, सरस्वती पूजा। वर्गः नाम देवालयः। तया भावनया जपोजल्पशिल्पं सकलमपि मुद्राविरचना गतिः प्रारम्यः इति तत्र श्लोकम् आगच्छति सौन्दर्यलहरं। यद्यद् करोमि तत्तदखिलं शम्भो तवाराधनम् इव यद्यद् वयं कुर्मः तत्सर्वं संस्कृताय अर्पणम्। यद्यद् कार्यम् अहं करोमि तत् संस्कृताय
संस्कृतपाठनाय अहं करोमि इति तत्र पङ्क्तेः संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृत एतादृशवचनानि श्रुत्वा को वा प्रेरणां न प्राप्नोति भगिनी? ललिता भगिनी सरलरीत्या गभीरं विषयं पाठितवती खलु? निश्चयेन एतानि वचनानि सर्वैः शिक्षकैः श्रोतव्यानि। आं महोदय। भगिनी स्मरति किम्? आदौ अहम् उक्तवान् अन्ते रत्नवत् एकः अंशः अस्ति इति। समयः आगतः। किम् इति जानाति वा? न न न भवानेव वदतु। इदानीमपि न जानामि। अस्तु अस्तु। वर्जीनिया राज्ये अस्माकं संस्कृतभारत्याः स्वकीयभवनमस्ति। बहु सुन्दरमस्ति। द्रष्टुमिच्छति वा? आं महोदय, अस्ति इति जानामि, परन्तु न दृष्टवती। द्रष्टुकामा अस्मि निश्चयेन। अस्तु, दर्शयामि। नमस्ते मित्राणि, मम नाम कृष्णशरण्या। अमेरिकादेशस्य राजधानीप्रदेशे संस्कृतभारत्याः भवनं पदं प्रति सर्वेषां स्वागतम्। यथा भारते अक्षरं तथैव अमेरिकादेशे पदम्। आगच्छन्तु पदभवनं पश्यामः। एतत् भवनं बहु पुरातनमस्ति। 1905 वर्षे निर्मितमस्ति। 2021 वर्षे संस्कृतभारत्या क्रीतम् अस्ति। आगच्छन्तु पदभवनम् अनन्तरं प्रविशामः। नमस्ते, मम नाम चिन्मयी। अन्तः आगच्छतु, पदभवनं दर्शयामि। गुरुकृपा सदनम् इत्यस्मिन् प्रकोष्ठे संस्कृतवर्गाः, मेलनानि, वेदपारायणं च भवन्ति। एषः ग्रन्थालयः। नैकानि पुस्तकानि अत्र सन्ति। पुस्तकपठनार्थम् अथवा लघुमेलनार्थं व्यवस्था अस्ति। वयं पाकशालां गच्छामः। नमस्ते, मम नाम लक्ष्मी मयूखः। इदानीं पाकशालां पश्यामः। एषा पदभवनस्य पाकशाला। अत्र शीतकं, खाद्यानि, द्रव्यः, स्थालिकाः, पात्राणि च सन्ति। अत्र चुल्लिः, आपातः, रश्मिचुल्लिः च सन्ति। पाककार्यार्थं सर्वं सिद्धम्। एषा पाकवस्तु प्रकोष्ठः। समीचीनं खलु? आगच्छतु, उपरि अट्टं गच्छामः। मम नाम अभिनवः। पदभवनस्य अट्टस्तरे 4 प्रकोष्ठाः सन्ति। एषः प्रथमः प्रकोष्ठः अस्ति। आगच्छतु। एषः द्वितीयः प्रकोष्ठः अस्ति। एषः तृतीयः प्रकोष्ठः अस्ति अथवा कार्यालयः। अत्र पदभवनस्य निर्वहणार्थं व्यवस्था अस्ति। एषः चतुर्थः प्रकोष्ठः अस्ति। प्रकोष्ठे बृहत् कपाटिका अपि अस्ति। एते प्रकोष्ठाः संस्कृतवर्गान् चालयितुम् उपयुक्ताः सन्ति। अपि च अत्र दूरात् आगतानाम् अतिथीनां वासार्थं व्यवस्था अस्ति। अस्तु, इदानीं पुस्तकभाण्डारं पश्यामः। नमस्ते, मम नाम वेदान्तः। पश्यतु, एषः संस्कृतभारत्याः पुस्तकभण्डारः। अत्र
भारतात् प्राप्तानि सहस्रसंस्कृतपुस्तकानि सन्ति। अमेरिकादेशे भिन्नभिन्नकेन्द्रेषु स्थलेषु च यानि पुस्तकानि विक्रयणार्थम् आवश्यकानि सन्ति तानि इतः एव प्रेष्यन्ते। एतदर्थम् अस्माकं पुस्तकविभागकार्यकर्तारः बृहत् परिश्रमं कुर्वन्ति। पुस्तकभण्डारः बहु सम्यक् अस्ति खलु? अस्तु, आगच्छतु। इदानीं वयम् अतिथिगृहं पश्यामः। नमस्ते, मम नाम बोधायिनः। एतत् अतिथिगृहम्। अत्र अतिथीनां निवासार्थं व्यवस्था अस्ति। पश्यन्तु, एषा पाकशाला अस्ति। अत्र प्रकोष्ठः अस्ति। अत्र शयनगृहम् अस्ति। अतिथीनां सौकर्यार्थं सर्वं सिद्धम्। आगच्छन्तु, बहिः वाटिकां विशालं क्रीडाङ्गणं च पश्यामः। नमस्ते, मम नाम विष्णु। पश्यन्तु, भवनं परितः सुन्दरी वाटिका अस्ति। भिन्न पुष्पयुक्त सस्यानि सन्ति। सुन्दरवृक्षाः सन्ति। आगच्छतु। अत्र पश्यतु, सुन्दरं पुष्पं खलु? अत्र कार्यानस्थानकम् अपि अस्ति। तत्र पश्यतु, बृहत् क्रीडाङ्गणं विशालं खलु? सुन्दरं पदभवनं, बालानां वर्णनमपि सुन्दरं। साक्षात् द्रष्टुम् इतोपि उत्सुका अस्मि। प्रेक्षकाः अपि तथा एव उत्सुकाः भविष्यन्ति इति न कोऽपि सन्देहः। आं भगिनि, अहमपि तथैव चिन्तयामि। यदा समयं प्राप्नोति एकवारम् आगन्तुं प्रयत्नं करोतु। अहं पदभवनं प्रति सर्वान् अपि आह्वातुम् इच्छामि। सर्वे आगच्छन्तु। अपि च सर्वेषां संस्कृतसप्ताहस्य शुभाशयान् ददामि। शान्तिमन्त्रम् उक्त्वा अद्य विरमामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।